वेल्कम् टु EPG पाठशाला। स्वागतं भवद्भ्यः। इदानीं पञ्चमः पाठः लघुशब्देन्दुशेखरे अच्सन्धिप्रकरणरूपः। तत्र स्थानिवदादेशोऽनल्विधौ इत्येतदधिकृत्य पाठद्वयं पूर्वं कृतम्। इदानीं तदेव अनुवर्तते। अत्र अधुना प्रचलति पाठे मुख्याः अंशाः भवन्ति। अनुबन्धकार्ये अनल्विधाविति निषेधो न, तथा अचः परस्मिन् पूर्वविधौ इति सूत्रमारभ्यते। तत्र पदकृत्यविचारः, अनन्तरं भावाभावयोः उभयोरप्यतिदेशः, स्थानिभूतादचः पूर्वस्य इति कथं, तथा पूर्वविधौ इत्यत्र कोऽर्थः इत्येते विषयाः अद्यतने पाठे भविष्यन्ति। पूर्वस्मिन् पाठे स्थानिवदादेशोऽनल्विधौ इति सूत्रे विधिग्रहणस्य प्रयोजनमुक्तम्। सामान्यातिदेशे विशेषानतिदेशः इति लोकन्यायः नात्र आश्रीयते, किन्तु विशेषातिदेशोऽप्यस्ति। तथा च त्वाप्रत्ययादिनिष्ठवलादित्वादिविशेषधर्माणामपि स्थानिवत्सूत्रेण ल्यबाद्य आदेशेषु अतिदेशे सति प्रपठ्य इत्यादौ आर्धधातुकस्य ड्वलादेः इति इडागमः प्राप्नोति इति तद्वारणाय अनल्विधावित्यत्र विधिग्रहणमुपयुज्यते इत्युक्तम्। विशेषातिदेशोऽस्ति इत्यत्र न ल्यपि इति लिङ्गमित्यपि तत्रोक्तम्। इदानीं कीतिङीति इत्येवम् अनुबन्धविशिष्टनिर्देशेन कृतानां विधीनाम् अल्विधित्वमस्ति वा इत्यादि विचार्यते। अत्र शेखरे वाक्यं वर्तते, अनुबन्धकार्ये तु अनल्विधाविति निषेधो न, अनुबन्धानाम् अनेकान्तत्वात् इति। न ल्यपीति लिङ्गात् विशेषाः अप्यतिदिश्यन्ते इति स्वीकृतम् इति प्रतिपादितं प्राक्। विशेषाः अतिदिश्यन्ते इति स्वीकारेऽपि कित्वधर्माश्रयविधेः अल्विधित्वात् अनल्विधाविति निषेधेनैव ईत्ववारणे सम्भवति। न ल्यपीति सूत्रं पुनरपि व्यर्थमेव किल इत्याक्षेपे समाधानमुच्यते अनुबन्धकार्ये इत्यादिना। अनुबन्धाः अनेकान्ताः, अनुबन्धाः एकान्ताः इति पक्षद्वयमस्ति। अनुबन्धा नाम इत्संज्ञकवर्णाः, तेषां तद्घटितसमुदायं प्रति अवयवत्वं नास्ति इति अनेकान्ताः इति पक्षस्य अर्थः। अस्मिन् पक्षे ककारस्य स्थान्यवयवत्व अभावात् तन्निष्ठ इत्संज्ञारूपधर्मस्य स्थान्यवयव अल्वृत्तित्व अभावात् अनल्विधाविति निषेधो न प्रवर्तते। ननु स्थान्यवयवत्व अभावेपि स्थानिसम्बन्धित्वसद्भावात् अनुबन्धस्य अल्त्वाच्च प्रवर्तत एव अनल्विधाविति निषेधः इति चेत् अत्र उच्यते, वस्तुतः अनुबन्धाः एकान्ताः इत्येव सिद्धान्तः। तथा च ककारानुबन्धस्य ककाराद्यनुबन्धस्य स्थान्यवयवत्वमेव, परन्तु अनुबन्धानाम् अल्त्वमेव नास्ति इति तत्र सिद्धान्तः। तत्र शेखरवाक्यं भवति, एकान्तत्वेपि शिद्ग्रहणेन तेषाम् अल्त्वव्यवहार अभावज्ञापनात् नानुबन्धकृतम् अनेकाल्त्वम् इति ज्ञापयति इति भाष्ये अल्त्वव्यवहार अभावबोधनद्वारा इति शेषः। यदि अनुबन्धानाम् अल्त्वेन गणनं स्यात् तर्हि अनेकाल्शित् सर्वस्य इति सूत्रे अनेकाल्ग्रहणेनैव इष् इत्यादौ अनेकाल्त्वे सिद्धे शिद्ग्रहणं व्यर्थं स्यात्। तथा च अनेकाल्शित् सर्वस्य इत्यत्र शिद्ग्रहणादेव ज्ञायते अनुबन्धानाम् अल्त्वव्यवहारो अल्व्यवहारो नास्ति इति। ननु भाष्ये इदमेव शिद्ग्रहणं ज्ञापयति नानुबन्धकृतम् अनेकाल्त्वम् इति परिभाषाम् इत्युक्तं, तदनेन विरुध्यते इति चेत् तत्र भाष्यस्य अयमर्थः, शिद्ग्रहणम् अनुबन्धानाम् अल्त्वव्यवहार अभावद्वारा नानुबन्धकृतम् अनेकाल्त्वम् इति परिभाषां ज्ञापयति इति। तथा च नास्ति तेन भाष्येण सह विरोधः। अत्र शेखरे वाक्यमस्ति, अनन्तरं ध्वनितञ्चेदं क्निति च गाङ्लिटि हलश्नः इति सूत्रेषु भाष्ये
तत्र आद्ये यासुटः ङिद्वचनात् ङिदादेशः ङितो न ज्ञाप्यत इत्युक्तम्। ङिति च इत्यत्र भाष्ये यासुटः ङिद्वचनात् ङिदादेशः ङितो न इति ज्ञाप्यत इत्युक्तम्। तदाशयः चिधातोः लङि उत्तमपुरुषैकवचने अचिनु मिप् इत्यत्र तस्थस्थमिपां तान्तं तामः इति सूत्रेण अमादेशे अचिनु अमु लकारस्य ङित्वात् आदेशेषु स्थानिवद्भावे सति अमः ङित्वेन गुणनिषेधः प्राप्नोति। अचिनु इत्यत्र उकारस्य तत्र गुणो न सिद्ध्येत्, परन्तु यासुट्परस्मैपदेषु उदात्तो ङिच्चा इति सूत्रे ङिच्चा इति कथनात् ज्ञायते ङिदादेशाः ङितो न भवन्ति इति। तथा हि यदि ङिदादेशः ङित् स्यात् तर्हि लिङः स्थाने कृतस्य तिङः ङित्वे सति तदवयवे यासुडागमे ङिद्वचनं व्यर्थं स्यात्। तथा च अचिनु अमु इत्यत्रापि अमः ङित्वाभावात् गुणः सिद्ध्यति। यदि अनुबन्धविषये अनल्विधाविति निषेधः स्यात् तर्हि अचिनु अमु इत्यत्र स्थानिनिष्ठङित्वधर्माश्रयगुणनिषेधे कर्तव्ये स्थानिवद्भावनिषेधात् गुण अप्राप्तौ ज्ञापकाश्रयणं व्यर्थं स्यात्। अनन्तरं शेखरे वर्तते द्वितीये गाङो ङित्वस्य सानुबन्धकादेशे इत्कार्य अभावज्ञापकता उक्ता इति। गाङ् लिटि इति सूत्रेण इङः धातोः गाङादेशः विधीयते। स्थानिवद्भावेन गाङादेशस्य ङित्कार्याणि सिद्ध्यन्ति चेत् किमर्थम् आदेशे ङित्करणम्? अतः आदेशे ङित्करणमेव ज्ञापयति सानुबन्धकस्य आदेशे स्थानिनः इतमाश्रित्य कार्याणि न कर्तव्यानि इति। परन्तु यदि अनुबन्धानाम् अल्पव्यवहारः वार्तिककृत्सम्मतः तर्हि अनल्विधावित्यनेनैव प्राप्तस्य इत्कार्य अभावस्य साधनाय आदेशे ङित्करणम् इत्युक्तं स्यात्, परन्तु ज्ञापकपरतया वर्णितं। तेन ज्ञायते अनुबन्धानाम् अल्त्वेन गणना नास्ति इति। शेखरे अस्ति तिबाद्य आदेशेषु पित्वा सिद्ध्या दूषितञ्च ज्ञापकम् इति। अर्थः सानुबन्धकस्य आदेशेषु इत्कार्यं नास्ति इत्यस्य अर्थस्य ज्ञापकं गाङो ङित्वम् इति च मतं तिरस्कृतं भाष्ये एव। तथा हि यदि सानुबन्धकस्य आदेशेषु इत्कार्यं न स्यात् तर्हि तिप् सिप् मिप् इत्येतेषाम् आदेशेषु पित्वप्रयुक्तकार्याणि न सिद्धेयुः। तस्मात् ज्ञापकत्वं न युक्तम्। इदानीं शेखरे वाक्यमस्ति अन्त्ये शानचः शित्वस्य सार्वधातुकादेशे अनुबन्धास्थानिवत्वज्ञापकत्वमुक्तम् उक्तदूषणैरेव दूषितञ्च अन्यथा अनल्विधाविति निषेधेन तत्त्व अप्राप्त्या ज्ञापकत्व असङ्गतिः तिबाद्य आदेशेषु पित्वाद्यसिद्धिश्चेति बोध्यम् इति। हलश्नः शानजहौ इत्यत्र शानजादेशे शित्करणं किमर्थम्? स्थानिनः स्नाप्रत्ययस्य शित्वादेव निर्वाहः सिद्ध्यति खलु इति प्रश्नः। तत्रोक्तं सार्वधातुकानाम् आदेशेषु स्थानिवद्भावेन तत्तदनुबन्धवत्वं न भवति इत्यत्र ज्ञापकं शित्करणम् इति। इदमपि ज्ञापकत्वम् असङ्गतम्। अनुबन्धानाम् अल्पव्यवहारोऽस्ति चेत् अनल्विधावित्यनेनैव तत्तदनुबन्धवत्व अभावसिद्धेः भाष्ये तिरस्कृतञ्च ज्ञापकत्वं। तथा हि यदि सार्वधातुकानाम् आदेशेषु स्थानिवद्भावेन तत्तदनुबन्धवत्वं न स्यात् तर्हि तिप् सिप् मिप् इत्येतेषाम् आदेशेषु पित्वप्रयुक्तकार्याणि न सिद्धेयुः। तस्मात् ज्ञापकत्वं न युक्तम्। इदानीम् अचः परस्मिन् पूर्वविधौ इति सूत्रं शेखरे आरब्धं। तत्र शेखरे वर्तते आदेशग्रहणमनुवर्तते तदनुरोधात् अच इति स्थानषष्ठी परस्मिन्नित्यादेशविशेषणं तदाह परनिमित्त इत्यादि इति। स्थानिवदादेशः इति वचनेन स्थानिवद्भावं विधाय तदा क्वचित् भवतः दोषान् परिहर्तुम् अनल्विधौ इत्यारब्धम्। अनल्विधाविति वचने सति सम्भवद्दोषपरिहाराय अचः परस्मिन् पूर्वविधौ इत्यारभ्यते। आदेशः स्थानिवत् इत्यनुवर्तते। अचः इति आदेशं प्रति विशेषणम्। अचः आदेशः इत्येव। अचः स्थाने आदेशः इत्यर्थः। षष्ठीस्थाने योगः इति परिभाषा अत्र प्रवर्तते। परस्मिन् इत्यपि आदेशं प्रति विशेषणम्।
परस्मिन् यः आदेशः इति, अर्थात् परनिमित्तकः आदेशः इत्यर्थः। तथा च परं निमित्तीकृत्य अचः स्थाने कृतः आदेशः पूर्वविधौ कर्तव्ये स्थानिवत् स्यात् इत्येवं सूत्रार्थः सम्पद्यते। उदाहरणं पट्व्या मृद्व्या तथा पठयति लघयति इत्यादि। यदा पदावधिक अन्वाख्यानम् आस्थीयते तदा पटुशब्दात् वोतो गुणवचनादित्यनेन स्त्रियां ङीषि ततः तृतीयैकवचने पटु ङी आ इति पदसंज्ञके समुदाये प्रक्रिया आरभ्यते। तदा नित्यत्वात् प्रथमम् ईकारस्य यणादेशे पटु य आ इति जाते उकारस्य अच्परगत्व अभावात् यणादेशो न सिद्ध्यति। परनिमित्तकः ईकारयणादेशः पूर्वस्य उकारस्य यणादेशे कर्तव्ये स्थानिवत् स्यात् इति स्थानिवद्भावेन अच्परगत्वात् उकारस्य यणादेशे पट् व य आ पट्व्या इति सिद्ध्यति। पठयति इत्यत्र पटुशब्दात् पटुं करोति पटुमाचष्टे इत्याद्यर्थे प्रातिपदिकाद्धात्वर्थे बहुलमिष्ठवच्च इति चुराद्यन्तर्गतगणसूत्रेण निचि ततः लटि तिपि शपि च पटु निच् शप् तिप् इत्येवं जायते। तत्र इष्टवच्च इत्युक्तत्वात् इष्ठन् प्रत्यये यथा प्रक्रिया तथैव निचिपरेपि प्रक्रिया भवति। ततश्च टेः इति सूत्रेण उकारस्य लोपे पट् नि अ ति इति जाते। इदानीं पट् इति अकारोपधः सञ्जातः। निचन्निमित्तीकृत्य कृतस्य उकारलोपस्य स्थानिवद्भावे तु सति अकारस्य उपधात्वं न भवति। तथा च अत उपधायाः इति वृद्धिः न भविष्यति। पठयति इति इष्टं सिद्ध्यति। एतत् सूत्र अभावे तु अकारस्य उपधात्वं भवति। तदा स्थानिवदादेशः इति पूर्वसूत्रेण अशास्त्रीये कार्ये अतिदेशः असिद्ध्य वृद्धौ पाठयति इति अनिष्टापत्तिः स्यात्। इदानीं शेखरे वाक्यमस्ति अच एव आदेशः इत्यर्थः इति। तेन मरुतमाचष्टे मारयति इत्यादौ वृद्धिः। परनिमित्तकः अच आदेशः इत्यत्र अचः स्थाने यः आदेशः इत्यत्र अचः एव स्थाने आदेशः इति तत्र विशेषः अर्थः उच्यते। अचः स्थाने यः आदेशः परनिमित्तीकृत्य कृतः सः स्थानिवत् इत्यत्र अचः स्थाने आदेशः इत्यस्य अच एव स्थाने कृतः आदेशः इत्यर्थः स्वीकार्यः। कुतः? लक्ष्यानुसारात्। तथा हि मरुत् इति प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति गणसूत्रेण तत्करोति तदाचष्टे इत्याद्यर्थे निचि तस्य च इष्टवद्भावात् टेः इति सूत्रेण लोपे उत् इत्यस्य लोपे मर् निच् इत्यभूत्। अत उपधायाः इति सूत्रेण वृद्धौ मार् इ इति स्थिते तिपि शपि गुणे अयादेशे मारयति इति सिद्ध्यति। यद्यत्र परनिमित्तकः उकारतकारयोः समुदायस्य लोपादेशः उकारस्यापि स्थाने कृतः आदेशः इति कृत्वा स्थानिवत् स्यात् तर्हि मर् इत्यत्र अकारस्य उपधात्वाभावात् वृद्धिः न सिद्ध्येत्। पठयति इत्यत्र तु अकारस्यैव स्थाने लोपः उकारस्यैव स्थाने लोपः अत्र तु उकारतकारसमुदायस्य लोपः इति विशेषः। अत्र शेखरे अनन्तरवाक्यम् अत्र सूत्रे प्रयोगे यः अच् तत् स्थानिकः इत्यर्थः न तु सूत्रे स्थानित्वेन उपात्ताच्च स्थानिक इत्यर्थः। तेन निलोपादेः अनेन स्थानिवत्वं सिद्ध्यति। अत एव चङ्परनिर्ह्रासे ण्यन्तात् निचि अवीवदत् इत्यादि सिद्ध्यर्थः निषेधसार्थकः इति। अयमाशयः वदधातोः निचि वादयति इति रूपं तस्य लुङि अवीवदत् इति वादयन्तं प्रयोजयति इत्यर्थे ण्यन्तात् पुनः निचि वाद् निच् निच् ततः लटि वादयति इत्येव रूपं। ततः लुङि चिलिलुङि इति सूत्रेण चलौ निःसृदृसृभ्यः कर्तरि चङ् इति सूत्रेण चलेः चङि नेरनिटि इति सूत्रेण उभयोरपि णिचोः क्रमेण लोपे वाद् चङ् इत्यवतिष्ठते।
नौचङ् उपधाया ह्रस्वः इति सूत्रेण उपधा ह्रस्वे अडागमे तिबि इकार इतश्च इति सूत्रेण इकारलोपे चङि इति सूत्रेण द्वित्वे अभ्यासकार्ये अवीवदत् इत्येव रूपमिष्यते। अत्र प्रथमणिचः लोपस्य अचपरस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावः भवति वा इत्याशङ्का। यदि नेरनिटि इति सूत्रस्य स्थाने एरनिटि इति सूत्रम् अभविष्यत् तर्हि इकारस्य स्थाने लोपः इति कृत्वा अचः परस्मिन् इति प्रवर्तते। परन्तु नेः लोपः इत्युक्तं तर्हि निलोपे कृते फलतः यद्यपि इकारस्यैव लोपः तथापि नेः लोपः इत्युक्तत्वात् अच्युत्वेन अचङ्गृहीत्वा आदेशस्य अविधानात् अचः परस्मिन् इत्यस्य कथं प्रवृत्तिः। तथा च आ वाद् चङ् त् इत्यवस्थायाम् उपधाह्रस्व अभावे द्वित्वे अभ्यासकार्येषु अविवादति इत्यादि अनिष्टापत्तिः। अत्र उच्यते नपदान्तसूत्रे क्विलुगुपधात्व चङ्परनिर्ह्रासकुत्वेषु उपसङ्ख्यानम् इति वार्तिककृता उक्तम्। अवीवदद्वीणां देवदत्तेन यज्ञदत्तः इत्यादौ अचः परस्मिन् इत्यनेन स्थानिवत्वात् नौचङ् उपधाया ह्रस्वः इति सूत्रेण विहितः उपधाह्रस्वो न सिद्ध्येत्। अतः तत्सिद्ध्यर्थं चङ्परनिर्ह्रासे स्थानिवद्भावप्रतिषेधो वक्तव्यः इति तत्र उच्यते। यदि अच्युत्वेन अचङ्गृहीत्वा विहितः आदेशः एव स्थानिवत् स्यात् तर्हि वार्तिकम् अनावश्यकम्। अतः वार्तिकादेव ज्ञायते आदेशविधायकसूत्रे स्थानिवत्वेन उपात्ताच्यस्थानिकः एव आदेशः इत्येवं निर्बन्धो नास्ति इति। अनन्तरं शेखरे विद्यते अच इति किम् आगत्य मलोपस्य स्थानिवत्वात् ह्रस्वस्य इति तुक् न स्यात् इति। सूत्रे अच इति पदस्य सार्थक्यं विचार्यते। सूत्रे अचः इत्यस्य अभावे परस्मिन् पूर्वविधौ इत्येव सूत्रं चेत् परनिमित्तकः आदेशः स्थानिवत् स्यात् पूर्वविधौ कर्तव्ये इत्यर्थः स्यात्। तथा च अच्स्थानिकः वा हल्स्थानिको वा भवतु परनिमित्तकश्चेत् पूर्वविधौ कर्तव्ये स्थानिवद्भावः प्राप्नोति। यथा आङ् गम् ल्यप् इति स्थिते अनुदात्तोपदेशवनति तनोत्यादीनाम् अनुनासिकलोपो झलिक्नीति वा ल्यपि इति सूत्रेण मकारलोपे आ ग ल्यप् इति जाते। इदानीं ह्रस्वस्य पितिकृति तुक् इत्यनेन तुगागमः इष्यते। परन्तु यदि मकारस्य लोपादेशः स्थानिवत् स्यात् तर्हि तेन व्यवधानात् तुगागमो न सिद्ध्येत्। सूत्रे अच इति सत्त्वे तु हल्स्थानिकस्य आदेशस्य स्थानिवद्भाव अभावात् व्यवधानाभावात् तुक् सिद्ध्यति। अनन्तरं शेखरे वर्तते परस्मिन्निति किम् युवजानिहि निङः स्थानिवत्वेन यलोपो न स्यादिति। तत्र सूत्रे परस्मिन् इति पदस्य सार्थक्यं विचार्यते। युवतिः जाया यस्य सः इत्यर्थे अनेकमन्यपदार्थे इति सूत्रेण बहुव्रीहौ युवति सु जाया सु इति स्थिते सुपोधातुप्रातिपदिकयोः इति सुब्लुकि जायायाः निङ् इति सूत्रेण निङादेशे पुंवद्भावे युवन् जाय् निङ् इति जाते नलोपः प्रातिपदिकान्तस्येति नलोपे लोपोव्योर्वलि इति सूत्रेण यलोपे युवजानि युवजानिहि इति रूपं सिद्ध्यति। अत्र निङादेशः न परनिमित्तकः। यदि सूत्रे परस्मिन् इति न स्यात् किन्तु अचः पूर्वविधौ इत्येव स्यात् तर्हि आकारस्य स्थाने कृतस्य निङादेशस्य स्थानिवद्भावे यलोपो न सिद्ध्येत्। परस्मिन् इति सूत्रे वर्तते चेत् निङादेशस्य परनिमित्तकत्व अभावादेव अचः परस्मिन् इत्यस्य अप्रवृत्तिः। अनन्तरं पूर्वविधौ इति पदस्य सार्थक्यं विचार्यते। तथा हि शेखरे वाक्यं पूर्वविधाविति किं नैधेयः निपूर्वात् धान्यः किप्रत्यये आतो लोपे तस्य स्थानिवद्भावात् त्र्यच्युतव्यपदेशविरोधात् स्वाश्रयद्व्यच्युतनिवृत्तौ ढगनापत्तेः इति। निपूर्वात् निपूर्वकात् डु धान्यधारणपोषणयोः इति धातोः उपसर्गे घोः किः इति सूत्रेण किप्रत्यये
नि धा कि इति जाते आतोलोप इटि च इत्यनेन आकारलोपे निध इ निधिः इत्येवं सिद्ध्यति। ततः द्व्यचः इतश्चानिञः इति सूत्रेण ढकि तस्य एयादेशे यस्येति च इति इकारलोपे आदिवृद्धौ नैध एया नैधेयः इति सिद्ध्यति। इतश्चानिञः इत्यनेन विहितः ढक् न पूर्वविधिः। तथा च सूत्रे पूर्वविधावित्यस्य अभावे अचः परस्मिन् इत्येव सूत्रं स्यात् तदा परनिमित्तकः अच आदेशः स्थानिवत् स्यात् इत्येव अर्थः। तदानीं ढकि कर्तव्येपि स्थानिवद्भावः स्यात्। किप्रत्ययनिमित्तकस्य आदोलोपस्य स्थानिवद्भावे निध आ इ इत्यस्य प्रातिपदिकस्य इदानीं त्रेच्त्वात् द्व्यचः इतश्चानिञः इत्यनेन विहितः ढक् न सिद्ध्येत्। ननु स्थानिवद्भावेन त्र्यच्त्वव्यपदेशेपि स्वाश्रयं द्व्यच्त्वम् आश्रित्य ढक् कर्तुं शक्यते इति चेत् तथा न। अतिदिश्यमानत्र्यच्त्वधर्मविरुद्ध स्वाश्रय द्व्यच्त्वाश्रित्य कार्यस्य अभावः इति सिद्धान्तात्। अतः अतिदिश्यमानधर्मविरुद्ध स्वाश्रयकार्यं न भवति। एवञ्च पूर्वविधौ कर्तव्ये एव स्थानिवद्भावः न तु परत्रविधौ इत्येतदर्थसिद्ध्यये तत्र सूत्रे पूर्वविधौ इत्यावश्यकम् इति। अनन्तरं शेखरे चिन्तितम् अत्र स्थानिनि सति यद् भवति तदादेशेपि भवति, स्थानिनि यत् न भवति तदादेशेपि नेति भावाभावयोरुभयोरपि अतिदेशः तत्र भावोदाहरणं निगाल्यते इति। अन्त्योदाहरणं पठयति इत्यादि स्थानिनिमित्तकं भवति आदेशनिमित्तकं न भवति इति च तदर्थः। अदुपधत्वसम्पादनद्वारा लोपनिमित्तिका वृद्धिः इत्याहुः इत्येव। सूत्रे अचः परस्मिन् पूर्वविधौ इति सूत्रस्थपदानाम् एकैकस्य अभावे को दोषः इति प्रतिपादितम्। इदानीं स्थानिवत् स्यात् इत्यंशं विशदीकरोति अत्र स्थानिनि इत्यादिना। यथा यवानां विषये मद्राः उशीनरवत् इत्युक्ते यवानां भावे विषये मद्राणाम् उशीनरतुल्यत्वम् इति वा यवानाम् अभावे विषये मद्राणाम् उशीनरतुल्यत्वम् इति वा वक्तुरभिप्रायः भवितुमर्हति। एवं प्रकृतेऽपि आदेशः स्थानिवत् इत्यतः पूर्वविधिं प्रति निमित्तत्वे वा निमित्तत्व अभावे वा विषये आदेशस्य स्थानितुल्यत्वम् अवगम्यते। यं पूर्वविधिं प्रति स्थानिनः निमित्तत्वं भवितुमर्हति तं प्रति आदेशस्यापि निमित्तत्वम् अतिदिश्यते। यं पूर्वविधिं प्रति स्थानिनः निमित्तत्व अभावः तं प्रति आदेशस्यापि निमित्तत्व अभावः अतिदिश्यते। यथा पूर्वविधिनिरूपितनिमित्तत्ववान् स्थानी तथा आदेशोऽपि। यथा च पूर्वविधिनिरूपितनिमित्तत्व अभाववान् स्थानी तथा आदेशोऽपि। स्थानिनिष्ठं निमित्तत्वं स्थानिनिष्ठः निमित्तत्व अभावश्च तत्तत् पूर्वविधिनिरूपितम् आदेशे अधिदिश्यते अचः परस्मिन् इत्यनेन। तत्र निमित्तत्वभावं प्रति स्थानिवद्भावस्य उदाहरणं निगाल्यते इति। तत्र एवं भवति प्रक्रिया। दीर्घान्तात् गृ धातोः निच् अचोञ्निति उरण्रपरः इत्येवं तत्र सूत्रेण वृद्धौ रपरत्वे गार् निच्। इदानीं ग्रो यङि अचि विभाषा इति सूत्रेण धात्ववयवस्य रेफस्य लत्वे गाल् निच्। ततः कर्मणि लटि सार्वधातुके इति सूत्रेण यकि लटः आत्मनेपदादेशे गाल् निच् यक् ते। इदानीं नेरनिडि इति निलोपे निगाल्यते निगाल्यते इति रूपम्। अत्र परनिमित्तकः अच आदेशः निजो लोपः। पूर्वविधिः लत्वं लत्वनिरूपितं निमित्तत्वं निचि विद्यमानं तदादेशे लोपे अधिदिश्यते। तथा च निगाल्यते इति निचः अभावेपि तत्र लत्वं तिष्ठति। निमित्तत्व अभावं प्रति स्थानिवद्भावस्य पठयति इत्युदाहरणं। तथा हि पटुं करोति इत्यर्थे वा पटुमाचष्टे इत्यर्थे वा पटुशब्दात्
प्रातिपदिकाधात्वर्थे बहुलमिष्ठवच्च इति वचनेन णिचि णिचः इष्ठवद्भावात् टेः इति सूत्रेण टिसंज्ञकस्य उकारस्य लोपे पट् णिच् इत्यवस्थायाम् अत उपधायाः इति सूत्रेण वृद्धिः प्राप्नोति। अत्र परनिमित्तकः अच आदेशः उकारलोपः पूर्वविधिः उपधावृद्धिः निरूपितनिमित्तत्व अभावः यथा स्थानिनः उकारस्य तथा तदादेशस्य लोपस्यापि तन्निरूपितनिमित्तत्व अभावः एव। एवं निमित्तत्वे निमित्तत्व अभावे च अधिदिश्यमाने किं फलति इति चेत् स्थानिनिमित्तकः एव पूर्वविधिः आदेशे कृतेपि भवति, आदेशनिमित्तकः पूर्वविधिः न भवति इति फलितम्। पठयति इत्यत्र उकारनिमित्तकः उपधावृद्ध्यभावः एव लोपादेशे कृतेपि भवति, न तु लोपादेशनिमित्तिका वृद्धिः। उकारस्य वृद्ध्यभावं प्रति कथं निमित्तत्वं, लोपस्य वा कथं वृद्धिं प्रति निमित्तत्वं? न हि कस्मिन्नपि सूत्रे तयोः तादृशं निमित्तत्वम् उच्यते इति चेत् अत्र उच्यते उकारे सति पकारोत्तरवर्तिनः अकारस्य उपधात्वाभावः ततश्च अत उपधायाः इत्यस्य अप्रवृत्तिः। उकारस्य लोपे कृते तु उपधात्वं भवति इति तद्वारा वृद्धिसूत्रप्रवृत्तिरिति तावता निमित्तत्वं तदभावश्च इति स्वीकर्तव्यम्। अनन्तरं शेखरे वर्तते स्थानिभूतादचः इति सूत्रे श्रवणात् व्याख्यानाच्च तस्यैव पूर्वत्वे अवधित्वमिति भावः इति। तत्र स्थानिवद् अचः परस्मिन् परनिमित्तकः अच आदेशः स्थानिवत् स्यात् स्थानिभूतादचः इत्येवम् अचः विशेषणत्वेन स्थानिभूतात् इत्येवम् अर्थः उक्तः कौमुद्य। तत्र तद् विशदीक्रियते। पूर्वविधौ इत्यत्र पूर्वशब्दश्रवणे अवध्याकाङ्क्षा भवति। कस्मात् पूर्वस्य विधाविति, स्थानिनः पूर्वस्य वा, आदेशात् पूर्वस्य वा, निमित्तात् पूर्वस्य वा, अन्यतमात् पूर्वस्य वा इति जिज्ञासा भवति। स्थानि आदेश परशब्दानां सूत्रे श्रुतत्वात् तेषु एव संशयः। तत्र किरतौ लवने इत्यादि सौत्रनिर्देशानुरोधि व्याख्यानात् लक्ष्यानुरोधि व्याख्यानाच्च स्थान्यवधिकमेव पूर्वत्वमिह स्वीक्रियते। स्थानिभूतादचः पूर्वस्य इत्येव। तथा हि लू अन इति स्थिते सार्वधातुक अर्धधातुकयोः इति सूत्रेण गुणे लो अन इति जाते यदि निमित्तात् पूर्वत्वमिह स्यात् अस्मिन् सूत्रे स्यात् तर्हि अवादेशः न सिद्ध्येत्। तथा च लवनमिति अवादेशविशिष्टः निर्देशोऽपि नोपपद्येत। किन्तु सूत्रकृत किरतौ लवने इत्येवं तत्र अवादेशविशिष्टनिर्देशः कृतः, तत एव एतत् ज्ञायते। तथा वैयाकरणः इत्यादि लक्ष्यासिद्धिरपि भवति यदि आदेशात् पूर्वस्य अचः इत्येवम् आदेशावधिकं पूर्वत्वमिह स्वीक्रियेत। तथा हि आङः वेश्च करणशब्देन क्रमेण समासे वि आकरण इति स्थिते इगोयणचीति यणादेशे व य आकरण इति जाते। ततः तद्धिते अण्प्रत्यये व य आकरण अण् इति जाते। तद्धितेष्वचामादेः इत्यनेन आदिवृद्धिः आकारस्य प्राप्नोति। परन्तु न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्याम् ऐच् इत्यनेन आदिवृद्धिनिषेधः क्रियते। ऐज आगमश्च विधीयते। व ऐ य आकरण इत्येव। यदि आदेशावधिकं पूर्वत्वम् आश्रीयेत तर्हि परनिमित्तकः यकारादेशः स्थानिवत् स्यात्। यकारात् पूर्वस्य ऐकारस्य आयादेशे कर्तव्ये इत्येवं तत्र व ऐ य इत्यत्र आयादेशः प्राप्नुयात्। स्थान्यवधिके पूर्वत्वे स्वीक्रियमाणे तु ऐजागमस्य स्थान्यवस्थायाम् अभावात् स्थानिवद्भावाभावात् तत्र आयादेशरूपदोषो न भविष्यति। अनन्तरं शेखरे इदं वाक्यमस्ति। पूर्वविधावित्यस्य
पूर्वसम्बन्धिन्येव शास्त्रविधेये कर्तव्ये इत्यर्थः इति। तेन पूर्वपरयोः विधौ न तेन आरतुः इत्यादौ ऋच्छत्तिरुताम् इति गुणस्य सवर्णदीर्घे न स्थानिवत्वम् इति। पूर्वविधिशब्दस्य पूर्वस्य विधिः पूर्वसम्बन्धी विधिः इत्यर्थः। स च पूर्वस्यैव विधिः ग्राह्यः न तु पूर्वपरयोः सम्बन्धी विधिः पूर्वविधित्वेन ग्राह्यः। तथा च एकः पूर्वपरयोः इत्यस्मिन् अधिकारे विहितानाम् आदेशानां पूर्वविधित्वेन ग्रहणम् अत्र न भवति। ऋधातोः लिटि तस्य तसि परस्मैपदानलतु इत्यादिना सूत्रेण अतुसि ऋ अतुस् इति स्थिते लिटि धातोरनभ्यासस्य इति सूत्रेण द्वित्वे ऋ अतुस् इति जाते उरत् उरण्डपरः इत्येवम् अभ्यास ऋवर्णस्य रपरे अकारे हलादिशेषे आ ऋ अतुस्। इदानीम् अत आदेः इत्यनेन दीर्घे आ ऋ अतुस् इति जाते ऋच्छतिरुताम् इति गुणे आ अऋ अतुः अतुस्। इदानीम् आकारस्य अकारस्य च अकस्सवर्णे दीर्घ इत्यनेन सवर्णदीर्घे आरतुः इति इष्टं रूपं सिद्ध्यति। यदि पूर्वपरयोः विधिरपि पूर्वविधित्वेन सूत्रे गृह्येत तर्हि अत्र परनिमित्तकस्य गुणादेशस्य स्थानिवद्भावेन ऋकारत्वे सवर्णाच् परगत्वाभावात् दीर्घो न सिद्ध्येत्। तथा च आरतुः इति इष्टं रूपं न सिद्ध्येत् इति दोषः।